हरिः ओम्। नमः सर्वेभ्यः। अद्य 20-उत्तर-द्विसहस्रतमवर्षस्य एप्रिल् मासस्य 12 दिनाङ्के गीताप्रवेशस्य प्रथमभागस्य 38तमकक्षार्थं सर्वेभ्यः स्वागतम्। ह्यस्तनकक्षायाः पुनस्मरणं दृष्ट्वा वयम् अग्रे सरामः। यः वयं 13 पाठः अहङ्कारविमूढात्मा इति पाठः आरब्धः अस्माभिः। तत्र बहुव्रीहिसमासस्य अध्ययनम् अस्माभिः क्रियमाणं वर्तते। तत्र बहुव्रीहिसमासः इत्युक्ते कः, पुनः तत्र के भेदाः सन्ति, पुनः तत्र प्रत्येकं भेदस्य अपि उदाहरणानि वयं पश्यन्तः स्मः। अत्र बहुव्रीहिसमासस्य लक्षणं भवति प्रायः अन्यपदार्थप्रधानः इति, तथैव अस्य समस्तपदस्य लिङ्गं कस्मिन्नपि लिङ्गे अपि भवितुम् अर्हति। अतः अयं समासः त्रिलिङ्गकः भवति इति जानीमः। तथैव तत्र भेदाः बहवः सन्ति, परन्तु अस्माकं पाठ्यपुस्तके एते त्रयः भेदाः सन्ति: सामान्यबहुव्रीहिः, व्यधिकरणबहुव्रीहिः, ञै बहुव्रीहिः इत्येवं। तथा अन्ये अपि सन्ति: संख्योत्तरपदः, संख्योभयपदः, पुनः उपमानपूर्वपदः, प्रादिबहुव्रीहिः, दिगन्तराललक्षणः, पुनः व्यतिहारलक्षणः, सः पूर्वपदः। एवं दशभेदाः सामान्यतया दृश्यन्ते। एकैकं वयं पश्यामः। अत्र सामान्यबहुव्रीहिः इति वदामश्चेत्, यदि अस्य अपरमपि नाम वर्तते समानाधिकरणबहुव्रीहिः इति। इत्युक्ते पदद्वयस्यापि समानविभक्त्यन्तत्वं भवति इति अर्थः। अतः अत्र उदाहरणानि भवन्ति: ऊढः रथः, येन सह ऊढरथः। अत्र ऊढरथ द्वयोः पदयोः अपि समाना विभक्तिः भवति, अतः समानाधिकरणबहुव्रीहिः इति उच्यते। परन्तु अत्र यत् शब्दस्य विभक्तिरूपम् अत्र न साम्यते, अतः येन इति तृतीयाविभक्तिः भवति, तत् अत्र न परिगण्यते इति कारणेन केवलम् अत्र ऊढरथ एतयोः पदयोः एव विभक्तिः परिगण्यते इति वयं स्मरामः। तदनन्तरम् अधीतं काव्यं यया सा अधीतकाव्या बालिका, तथैव पतितानि पर्णानि यस्मात् सः पतितपर्णः वृक्षः। एवं वयम् उदाहरणानि वयं दृष्टवन्तः। पुनः तत्र यत् शब्दस्य या विभक्तिः तत्र प्रयुज्यते तदनुसारं अस्य सामान्यबहुव्रीहिसमासस्य पुनः अन्तर्भेदाः भवन्ति। यथा द्वितीयार्थबहुव्रीहिः, तृतीयार्थबहुव्रीहिः, एवं तत्र सप्तम्यर्थबहुव्रीहिः पर्यन्तं भेदाः भवन्ति। परन्तु अत्र प्रथमार्थबहुव्रीहिः न भवति। यदि तथा भवति तर्हि तत्पुरुषसमासः भवति इति कारणेन तत्र प्रथमार्थबहुव्रीहिः न स्वीक्रियते। सो एवं सामान्यबहुव्रीहिः अस्माभिः अधीतः। तथैव व्यधिकरणबहुव्रीहिः, तत्र व्यधिकरण नाम्ना ज्ञायते। अत्र द्वयोः पदयोः समानविभक्त्यन्तत्वं न भवति इति व्यधिकरणबहुव्रीहिः समासः इति उच्यते। अत्र उदाहरणं वर्तते: चन्द्रः शेखरे यस्य सः चन्द्रशेखरः, शिवस्य विशेषणम्। अत्र चन्द्रशेखर द्वयोः पदयोः विभक्तिः समाना नास्ति। अत्र चन्द्र इत्यस्य प्रथमाविभक्तिः, शेखरे इत्यत्र सप्तमविभक्तिः वर्तते, अतः व्यधिकरणबहुव्रीहिः इति उच्यते। पुनः एवं उदाहरणानि वयं दृष्टवन्तः। पुनः क्वचित् विभक्तेः लोपः अपि न क्रियते, यथा कण्ठे कलः, अतः तादृशसमासः अलुक्समासः इति उच्यते। सो एवं यः वयं समापितवन्तः। अत्र ञै बहुव्रीहिः इति अग्रिमः भेदः। इत्युक्ते तत्पुरुषे एव वयं दृष्टवन्तः। नै इत्युक्ते नास्ति, न विद्यमानं, न वर्तते इत्यस्मिन् अर्थे नै इति तस्य प्रयोगः भवति। यथा न पुत्रः, न धर्मः, अधर्मः, न पुत्रः, अपुत्रः, तथा अधर्मः, असत्यं, तत्र अकारः यः अस्ति तत् नै समासेन तत्र भवति इति तत्पुरुषे वयं ज्ञातवन्तः। तथैव अत्रापि अविद्यमानः पुत्रः यस्य सः अपुत्रः इति अत्र उदाहरणं वर्तते। अविद्यमानः पुत्रः यस्य सः
one who does not have a son is called aputraha. Aputra means a person who does not have a son. So avidyamanah putrah yasya sah aputrah तथा अविद्यमानम् अपत्यं यस्य सः अनपत्यं क्षम्यताम् अनपत्यः इति उच्यते. So one who does not have any kid like a son or daughter, he is called as anapatyah. तथैव अविद्यमाना पुत्री यस्य सः अपुत्रीकः. One who does not have the daughter, he is called अपुत्रीकः. अत्र पुनः कप् प्रत्ययः भवति. किमर्थम् इत्युक्ते पुत्री शब्दस्य अन्ते ईकारः दीर्घीकारः वर्तते इति कारणेन तत्र कप् प्रत्ययः निश्चयेन नित्यं भवति इति जानीमः. अतः अपुत्रीकः इति भवति. तथैव अविद्यमाना विद्या यस्य सः अविद्यः. अत्रापि one who does not have vidya is called avidyah. अत्र विद्या इति आकारान्तशब्दः पुनः तस्य ह्रस्वत्वं भवति इति ह्यः वयं दृष्टवन्तः. अतः अविद्यः इति भवति. पुनः अविद्यमानं धनं यस्य सः अधनः. one who does not have money or the wealth is called अधनः. पुनः अविद्यमानः शिष्यः यस्य सः अशिष्यः. one who does not any guru, one who does not have any shishya is called asishyah. So एवं वयं उदाहरणानि द्रष्टुं शक्नुमः. अत्र सामान्यतया विग्रहवाक्ये अविद्यमान इत्यस्य प्रयोगः सामान्यतया क्रियते. तदेकं स्मरामः. पुनः अत्र पश्यामश्चेत् अपुत्रः इति वदामश्चेत् अर्थः द्विधा भवितुम् अर्हति. अत्र पुत्रशब्देन नै तत्पुरुषे अपि अपुत्रः. पुनः अत्र एतादृश बहुव्रीः नै बहुव्रीहौ अपि एतादृश अपुत्रशब्दरूपं भवति. अत्र तत्पुरुषे अपुत्रः इत्युक्ते इस् नाट् ए सन्. सः अपुत्रः मीन्स् इस् नाट् ए सन्. तथैव अत्र अपुत्रः यदि बहुव्रीहौ तस्य प्रयोगः भवति तदानीं सः यस्य पुत्रः न विद्यमानः इति अर्थः भवति. सो एवम् अत्र यदि अपुत्रः इति दृश्यते अस्माभिः तर्हि साक्षात् बहुव्रीः इति वक्तुं न शक्नुमः. नो चेत् तत्पुरुषः वा इति वक्तुं न शक्नुमः. किमर्थम् इत्युक्ते तत्र सन्दर्भवेलायां कथं तस्य प्रयोगः कृतः वर्तते इति दृष्ट्वा एव अर्थः अवगन्तव्यः भवति. अस्माकं पुस्तके यदस्ति तत् पठामः. यथा पूर्वम् एकैकं पठित्वा अर्थमपि वक्तुं प्रयतामहे. अधनः जनः किमपि क्रेतुं न शक्नोति. So a person who doesn't have money cannot buy anything. विग्रहवाक्यम् अविद्यमानं धनं यस्य सः अधनः. Here dhanam is actually I went to the next one. Maybe you can come again for the question. अविद्यः जीवने कष्टम् आप्नोति. One who doesn't have education will suffer difficulty in life. समीचीनम्. अविद्यः इत्यस्य अविद्यमाना विद्या यस्य सः अविद्यः. समीचीनम्. So you are asking some question, right? Yes, I was asking. So this avidyamanam will depend upon the gender, that is the lingam. Dhanam, if it is dhanam, it will be avidyamanam. Vidya, avidyamana vidya. So here, okay. Avidyamana vidya, okay. Avidyamanaha sishyah, avidyamanam dhanam. Okay, but Samastapadam will be according to the saha adhanaha. So like that it will be. Yes. So if it is sa, it will be adhana. Avidyamanam yasya sa adhana. Astu mahodaya. Okay. अशिष्यः गुरुः उपहासपात्रं भवति. अशिष्यः अविद्यमानः शिष्यः यस्य सः अशिष्यः.
अविद्यमानः शिष्यः यस्य सः अशिष्यः गुरुः उपहासपात्रं भवति. He is a like laughing stock for the guru. He is the ashishya, means who is the one who is not a real shishya. What do you call that? How do you say that? Ashishya. Can you repeat the meaning? What's the meaning of ashishya? Ashishya is avidyamana shishya. Artha Angla Bhashya. That means the one who does not exist. No, how do you say that? Like avidyamanam dhanam, the wealth is not there, so it is like that. Avidyamana shishya. One who does not have the shishya is called ashishya. Oh, okay. Sorry. Yeah, I understood it wrong. Yeah. Ashishya. That means a guru who does not have a shishya is a upahasa patram bhavati. Upahasa is like laughter. What upahasa means? Yes. What is? Yeah, he'll be laughed by many people, or he'll be laughed. Yeah. Okay. Sorry. Hari Om. Namaste. Hari Om. अनपत्यः अनुदिनं दुःखम् अनुभवति. सो अविद्यमानम् अपत्यं दुःखम् अनुभवति. यस्य सः अनुदिनं दुःखम् अनुभवति. Meaning a person who does not have any children, he suffers every day. He goes through difficulties or sorrow, experiences sorrow every day. समीचीनं. तथैव एतानि सर्वाणि न बहुव्रीः समासस्य उदाहरणानि. अविद्यमानमिति पदं सुबन्तेन समासं प्राप्नोति. समासे जाते विद्यमानपदस्य विकल्पेन लोपः भवति. प्रायः बहुव्रीहिः उत्तरपदार्थप्रधानः इति लक्षणम् अत्रापि सङ्गच्छते एव. अतः अत्रापि उत्तरपदार्थस्य एव प्राधान्यम्. यथा अविद्यमानः शिष्यः यस्य सः अशिष्यः गुरुः इति अर्थः. अत्र सर्वत्रापि न विद्यते शिष्यः यस्य सः इत्यादीनां प्रकारान्तरेण विग्रहवाक्यं प्रदर्शयितुं शक्यम्. तथैव अग्रे एतेषु गीतावाक्येषु स्थूलाक्षरैः मुद्रितानां समस्तपदानां विग्रहवाक्यं लिखितं. यथा पूर्वं वयम् एकवारं पठामः. तत्र पठित्वा तत्र एक कोऽपि शब्दः समस्तशब्दः भवति चेत् तस्य विग्रहवाक्यं वदामः. न केवलम् अत्र स्थूलाक्षरैः मुद्रितानां, परन्तु सर्वेषामपि वयं वदामः. यदि तत्र समासः भवति तर्हि समासस्य विग्रहवाक्यं वदामः. प्रायशः इदानीं वक्तुं शक्नुमः. अस्तु, प्रयतामहे. अनन्तः चास्मि नागानां वरुणो याद सामहम्. अनन्तः बहुव्रीहिः. विग्रहवाक्यम् अनन्तः. अविद्यमानः अन्तः यस्य सः. अनन्तः अविद्यमानम् अन्तं यस्य सः अनन्तः. अविद्यमानम् अन्तम् यस्य सः अनन्तः. सो अर्थः अपि अनन्तः च अस्मि नागानां. So among the Nagas, I am Ananta, and what is Yada Samaham? Yada इत्युक्ते जलजन्तु इति वक्तुं शक्यते. Oh, जलजन्तुः. So among the Jalajantu, I am Varuna. यो मामजम् अनादिं च वेत्ति लोक महेश्वरम्. अनादिं
अविद्यमानः आदिः यस्य तम् who यो माम् अजम् अनादिं च no beginning, he who knows me as unborn or beginning is free from all sins. Know me as a great Lord. Yo mom. Anadin is no beginning or end. Unborn or beginning. It is just talking about the Adi, it's not talking about the Anta. No, I'm not born or not beginningless. He's referring to himself as Krishna is referring to himself. Not born or beginning. One who knows me like this is free from all sins. Where is the free from all the things? It is given in this 10.3 sloka. Yo Mamadam. Okay, it's in other part of the shloka, but in the current shloka, Loka Maheshwaram Tasya Vigraha Vakya. अविद्यमानः आदिः यस्य तम् समीचीनं परन्तु अत्र लोकमहेश्वर तस्य विग्रहं माम् is विद्याविभक्ति. He refers to the Lord. No, I'm not sure. अविद्यमानः आदिः यस्य तम्. अस्तु मया एकवारं उच्यताम्. अत्र यो मामजम् अनादिं च वेत्ति लोकमहेश्वरम्. अत्र माम् अजम् अनादि लोकमहेश्वरम् इत्यत्र विशेषणविशेष्यभावः वर्तते. अजम् इत्युक्ते न जायते इति अज. तत्र उपपदतत्पुरुषसमासः वर्तते. पुनः अनादिः तत्र आदिः न वर्तते इत्युक्ते न विद्यमानम् आदि इति यस्य सः अनादि इति विग्रहवाक्यं. पुनः लोकमहेश्वरं तत्र पुनः समासद्वयं तत्र वर्तते. महांश्च ईश्वरश्च महेश्वरः. पुनः लोकस्य महेश्वरः लोकमहेश्वरः. पुनः तस्य द्वितीया लोकमहेश्वरं. सो एवं विग्रहवाक्यं भवति. सो one who knows me, who is ajam, who does not have birth, anadi, who does not have the beginning, and one who is the Maheshwara for the entire Loka. One who knows me, that's the first part of the shloka. The second part continues after that. First, agre gichamah. हरि ओम्. यदि मां प्रतीकारम् अशस्त्रं शस्त्रपाणयः तत् पूर्वमेकम् अस्ति. अनिकेतः अनिकेतः स्थिरमतिः भक्तिमान्ये प्रियो नरः. सो अनिकेतः one who is homeless, one who does not have a place to stay. Stiramiti. So न विद्यमानः निकेतः यस्य सः स्थिरम् इति. So that is a sandhi there. There's stiramiti. So they think this is constant. Stiram iti bhakta manne priyo naraha. Priyo nara bhakta manne. Not sure about the meaning of bhakta manne. अस्तु मया भक्ति मान्ये. अनिकेतः. अस्तु अत्र अनिकेतः निकेतः न वर्तते अस्य इति अनिकेतः. पुनः स्थिरमतिः स्थिरा
मतिः यस्य सः स्थिरमतिः पुनः भक्तिमान् यस्य वा यस्मिन् वा भक्तिः वर्तते इति भक्तिमान् मे मम प्रियः नरः one who is not having attachment with the home or the residence plus one who has a firm mind one who has bhakti with him bhakti with him is my beloved person. Oh, very nice, sir. Okay, this is Bhakti Man Me. Okay. Okay, sir. Yeah, very nice. Yeah, thank you. यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः माम अप्रतीकारम् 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 will be that nai tatpurusha okay then ashastram is avidyamanam shastram yes shastram yes avidyamanam shastram yasya tam then shastrapanaya will be shastram panau panayah so yesham yesham te shastrapanayah and mam pratikaram what it is that is it correct mam अत्र माम् अप्रतीकारम् अशस्त्रम् इति विशेषणविशेषभावः तत्र वर्तते अत्र प्रतीकारः न विद्यते यस्य सः अप्रतीकारः तम् अप्रतीकारम् इति अर्थः पुनः अशस्त्रं भवती उक्तवती न विद्यते न विद्यते शस्त्रमस्य इति अशस्त्रं पुनः अत्र अर्थः मां to me I think it's the other part of the sentence is missing here so it just says me and apratikaraha I am who does not have any revenge within me plus ashastram one who does not have any shastra in my any shastra with me and that's the dvitiya I think the hanyuhu iti is the verb there in the shloka I guess the shastrapanayah hanyuhu the shastrapanya one who has the shastra in the hands can kill me that's what it's Arjuna says this so this apratikaram is nai bahuvrihi it is not tatpurusha it's not tatpurusha okay astu janma bandha vinirmuktaah padam gacchati anamayam इति न विद्यमानः आमयः यस्य तत् अनामयम् is beyond evil beyond janma amaya has been evil anamayam amaya illness and anamaya is healthiness troublesome Hari Om anamaya beyond evil anamaya is one without illness न विद्यमानः आमयः यस्य समीचीनम् अस्तु अत्र जन्मबन्धविनिर्मुक्ताः अत्र समासः एवं भवितुमर्हति जन्म एव बन्धः इत्येवं तत्र समासः भवति इदानीं भवद्भिः समासनाम वक्तुं शक्यते इति मन्ये
जन्म एव बन्धः इति जन्मबन्ध जन्मबन्धैः विनिर्मुक्ताः क्षम्यतां जन्मबन्धात् विनिर्मुक्ताः इति सप्तमी तत्पुरुष समासः अतः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्ति they who broke the connection with the janmabandha they reach the padam the position or they reach the sorrowlessness or illness healthy place. That's what it means. अनपेक्षः शुचिर्दक्षा उदासीनो गतव्यतः अनपेक्षः अविद्यमानः अपेक्षा यस्य सः that is one who is not having any expectation or dependence. Suchi daksha, suchi pure, one who is pure and one who is prompt. Udasino, one who is not troubled or sad. Udasino, troubled. You can say free from affection or free from. He is not involved in anything. That's what is Udasina. Who is not troubled. That's how we are talking. Who is not troubled. Also, he is talking about one who is not having expectation or dependence, and one is pure, one is prompt, one who is not having any concern, and one who is untroubled. अत्र अनपेक्षः न विद्यते अपेक्षा इति अनपेक्षः इस्य सः इति भवति पुनः शुचिः दक्षः पुनः उदासीनः पुनः गतव्यथः अत्र गतव्यथः तत्रापि गता व्यथा यस्य सः गतव्यथः इति विग्रहवाक्यं तत्रापि बहुव्रीहि समासः वर्तते पुनः सामान्य बहुव्रीहि तत्र भवति अनन्यचेताः सततं यो मां स्मरति नित्यशः अनन्यचेताः अनन्यम् अविद्यमानम् अन्यं येन चेत् so we'll take only ananyam here, not the chetaha. Ananyam. Avidyamanam. You can try giving some vigrah, then we'll correct it. Avidyamanam anyam ananyam. Yo mam smarati nityashah. With ananya chetaha. So yena saha. Okay. Ananya cheta is with undeviated mind. Yes, that's correct. Meaning is correct, but how would be the vigraha vakyam? So it will be yena saha. Yena. With undeviated mind, who remembers? Yeah. Continue. No, I was just from the meaning I was trying to find out how it is. So a person who remembers me with an undeviated mind, nityashah, with that is daily, nitya, always. Again and again. So continuously, that's the meaning. अस्तु अत्र अनन्यचेताः अन्यस्मिन् चेतः यस्मिन् सः अन्यचेतस् तत्र अन्यचेताः इति तत्र समासः पुनः न अन्यचेतस् अनन्यचेतस् इति तत्र तत्पुरुषसमासः भवितुम् अर्हति प्रथमं बहुव्रीहि तस्मात् तत्पुरुषसमासः अपि भवितुम् अर्हति नो चेत् अनन्यस्मिन्
क्षम्यताम् अनन्यस्मिन् चेतः अत्र अनन्यस्मिन् न अन्यम् अनन्यं तस्मिन् अनन्यस्मिन् चेतः यस्य सः इति पुनः तत्र बहुव्रीहि समासः भवति प्रथमं तत्पुरुष नो चेत् अनन्तरं बहुव्रीहि नो चेत् प्रथमं बहुव्रीहि अनन्तरं तत्पुरुषसमासः अत्र नै बहुव्रीहि न विद्यते इत्येव मम मतिः Mahoday, all these are very tough now to get the Vigraha Vakyam. How will we do it? It's very difficult. I think more we see the shlokas and read the Vyakyanas, we can remember few of them. But in the shlokas, they won't be giving these how to get the Vigraha Vakyam and all that, isn't it? So that's why you have to refer the Vyakyanas of the Acharyas. Few Acharyas, they generally give the Vigraha Vakyam for these Samastapadam. Oh, so from Bhagavad Gita also they are giving all these shlokas. There are many commentaries are written on the Bhagavad Gita, right? So few of them they give the Vigraha Vakyam for the Samastapadam. And even if you see for Bhagavad Gita, the next level, the GP2, in that book we have seen they have given Samasta Vigraha for all the shlokas. Oh, that is all the 700 shlokas. It will be there, huh? Yeah, all 700 shlokas are covered along with the all samasa information plus Vyakarana information. Everything is covered. Okay. All we have to do in the next, we are not going to learn anything. We just have to read the shloka and we will do this kind of Vigraha Vakyams, and we frame ourselves the Anvaya and we will understand the meaning. That's how it's going to be the next level. Okay. Astu Mahodaya. Dhanyavadah. धन्यवादः. अस्तु अत्र न तत्पुरुषसमासः अस्माभिः पूर्वत्र पाठे ज्ञातः तत्र उत्तरपदार्थः प्रधानः अत्र तु अन्यपदार्थः प्रधानः इति भेदः अत्र यद्यपि बहुव्रीहि समासस्य अन्येपि भेदाः सन्ति तथापि संक्षेपदृष्ट्या तेषां विवरणं न कृतमिति बोध्यम् अत्र अस्माकं पाठे न कृतमिति बोध्यम्. So that's all for today. Thanks for watching this video online. If you have any queries or if you want to interact with teachers or course students, log into forum.sanskrit.today. Subscribe to this channel sanskrit.today to watch more videos like this. Share this video with your friends and interested people or group. Make use of the comment section below the video for posting any suggestions or feedback about this session or the series. Finally, click on the like button of this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadah.